श्रीशङ्कराचार्यविरचित श्रीमीनाक्षीपञ्चरत्नम् उद्यद्भानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्टीं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्म सुरेन्द्रसेवितपदाम् तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिम् मुक्ताहार लसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां षिञ्जन्नूपुर किङ्किणी मणिधरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेविता मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिम् श्रीविद्या शिववामभागनिलया ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्राङ्कित बिन्दुमध्यवसतीं श्रीमत्सभानायकी श्रीमच्छखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिं श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजा वीणा वेणो मृदङ्गवाद्यरसिकां नानाविधाडम्बरां मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिं नानायोगी मुनीन्द्रहृन्निवसतीं नानार्थसिद्धिप्रदां नानापुष्पविराजितां घ्रियुगलां नारायणेनार्चितां नादब्रह्ममयीं परात् परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिम्